देवीनारायणीयं दशकं 10 शक्तिप्रदानम्। ततो विमानात् जविष्णुरुद्रा त्वद्गोपुरद्वार्यवरुह्य सद्यः स्त्रियः कृता देवि तवेच्छयैव सविस्मयास्वन्निकटं समीयुः। कृतप्रणामास्तव पादयुग्म नखेषु विश्वं प्रतिबिम्बितं ते विलोक्य साश्चर्यममोघवाग्भिः पृथक् पृथक् तुष्टुवुरम्बिके त्वाम्। नुते प्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाय रक्षार्थशक्तिं हर मे महालक्ष्म्याख्यां च लीला निरते ददात। गौरीं महाकाल्यभिधां च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ती बद्धाञ्जलिं स्तान् स्मितपूर्वमात्त। ब्रह्मन् हरे रुद्रमदीयशक्ति त्रयेण दत्तेन सुखं भवन्तः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्तु मे शासनया विनीताः। मान्या भवद्भिः खलु भक्तयो मे स्याच्छक्तिहीनं सकलं विनिध्यम् स्मरेत मां सन्ततमेव मुक्त्वा प्रस्तापयामासिततां स्त्रिमूर्तीन्। नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वं गता आरुरुहुर्विमानम् सद्यस्तिरोदाससुधासमुद्रो द्वीपो विमानश्च तिरो बभूवुः। एकार्णवे पङ्कजसन्निधौ च हतासुरे ते खलु तस्तिवांसः दृष्टं नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति च न व्यजानन्। ततस्त्रयस्ते खलु सत्यलोक वैकुण्ठकैलासकृतादिवासाः ब्रह्माण्डसृष्ट्या दिशु दत्तचित्ताः त्वां सर्वशक्तामभजन्त देवी। सुधासमुद्रं तरलोर्मिमालं स्थानं मणिद्वीपमनोपमं ते मञ्चे निषण्णां भवतीं च चित्ते पश्यानि ते देवि नमः प्रसीद। श्रीमात्रे नमः।